श्रीवेङ्कटेशस्तोत्रम् हरि ओं वेङ्कटेशो वासुदेवा प्रद्युम्नो मितविक्रमा सङ्कर्षणोऽनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दना पद्मनामो वेङ्कटाचलवासिना सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सला गोविंद गोपतीकृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण श्रीधर पुंडरी काक्षा स्तुतो हरि हरिश्री नृसिंह पुत्राकार कारपुरातना रमानाथोमही भर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियश्शान्तो ब्रह्मादीनां वरप्रदा श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासा श्री अच्युतानन्दगोविन्द अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णो रमीत तेजसः त्रिकाले यपठे नित्य पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रन निर्धन धनवान् रोगार्तो मुच्यते रोगा बद्धो मुच्यते बंधना यज्ञद्दिष्टतमं लोके तत्तत् प्रात्प्रोत्यसंशयः ऐश्वर्यं राजसन्मानं मुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावीपरमानन्द त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीकृष्णार्पणमस्तु श्रीवेङ्कटेशध्यानं श्रीवत्सम्मणिकौस्तुभं च मुकुटं केयुरमुद्राङ्कित विभ्राणं वरदं चतुर्भुजधरं पिताम्बरोद्भ्रासितं मेघश्यामतनुं प्रसन्नवदनं पुल्लारविन्देक्षणं ध्यायेद् वेङ्कटनायकं हरिरमादिशं सुरैरवन्दितं वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमोदयो न भूतो न भविष्यति मुरारीजगन्नाथनारायणाहो कृपासागरा अच्युतामाधवाहो मधुसुखदना श्रीधरा भाग्यवन्ता नमस्कारः वेङ्कटेशासमर्था श्रीविष् विष्णुस्तवनम् नमो ब्रह्मण्यदेवाय गोब्रह्मन्हिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेवनमस्कारकेशवं प्रति गच्छति श्रीविष्णुस्मरणं प्रातः स्मरामि भवभीर्तमहार्तिशान्ते नारायणं गरुडवाहन अब्जनाभं ग्राहाभिभूतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रं प्रातर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलं परमस्य पुंसा नारायणस्य नरकारणवतारणस्य पारायणप्रवणविप्रपरायणस्य प्रातर्भजा मे भजतां भयंकरन्तं प्राक्सर्वजन्मकृतपापभयापहत्यै योग्राहवक्रपतिताङ्गरिगजेन्द्रघोरशोकप्रणाशनकरो धृतशङ्खचक्रः श्लोकत्रयमिदं पुण्यं प्रात्त प्रात प्रात्तपठेन्नरः लोकगुरुत्रय तस्मै दद्यादात्मपतिं हरिम् ॐ विष्णवे नमः